बिहार पश्चिम बंगाल राज्ययोः अद्य महाप्रचारं कुर्यात् प्रधानमन्त्री नरेन्द्र मोदी। गया पूर्णिया स्थानयोः जनसभे सम्बोध्य पश्चिम बंगालस्य बालूरघाट रायगंज स्थानयोः जनसभे कुर्यात् प्रधानमन्त्री। ऐषमः निर्वाचनसमाह्वाने भाजपा नेतॄणां महाप्रचारः प्रवर्तमानः। जेपी नड्डा तमिलनाडु राज्ये प्रचारयात्रात्रयं कुर्यात्। तत्रैव अमितशाहः जम्मू उत्तराखण्ड मध्यप्रदेश इत्येतेषु क्षेत्रेषु कुर्यात् जनसभाः। निर्वाचनरणे विपक्षिदलानि अपि सन्ति सक्रियानि। मल्लिकार्जुन खड़गेः नागालैंड इत्यस्य दीमापुरे, प्रियंका गान्धिः अगरतलायां कांग्रेस प्रत्याशिभ्यः करिष्यतः प्रचारम्। बसपा प्रमुखा मायावती बिजनौर इत्यत्र कुर्यात् प्रचारयात्रां। तत्रैव मैनपुर इत्यत्र सपा प्रत्याशिनी डिम्पल यादवः अद्य कुर्यात् नामाङ्कनम्। डोनाल्ड ट्रम्प इत्येषः आपराधिकं प्रकरणं सम्मुखीकुरुते। गुप्ततया धनादानप्रकरणे तस्मिन् गभीराः आरोपाः सन्ति। आपराधिकप्रकरणं सम्मुखीकुर्वन् प्रथमः पूर्वसंयुक्तराज्यामेरिकीयः राष्ट्रपतिः संवृत्तः ट्रम्प इत्येषः। चैत्रमासस्य शुक्लपक्षस्य अद्यास्ति अष्टमी तिथिः। नवरात्रपर्वणः च अष्टमं दिनम्। महाष्टम्यां श्रीदुर्गायाः महागौरीस्वरूपस्य अर्चनार्थं मन्दिरेषु श्रद्धालूनामस्ति महासम्मर्दः। IPL इति क्रिकेट क्रीडा प्रतियोगितायाम् अद्य कोलकाता नाइट राइडर्स इत्येतस्य दलस्य राजस्थान रॉयल्स इति दलेन समं साम्मुख्यं भवेत्। तावत् गतदिने क्रीडिते रोमाञ्चके द्वन्द्वे सनराइजर्स हैदराबाद इत्येतत् दलेन रॉयल चैलेंजर्स बेंगलुरु इति दलं 25 धावनाङ्कैः पराभूतम्। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। लोकसभा निर्वाचन प्रचारमुद्दिश्य प्रधानमन्त्री नरेन्द्र मोदी अद्य बिहार पश्चिम बंगालयोः यात्रायां भविष्यति। राष्ट्रीय जनतांत्रिक संयुतेः समर्थने प्रचारक्रमे सर्वादौ प्रधानमन्त्री बिहार राज्यस्य गयास्थलं प्राप्नुयात्। अवधेयमिदं यत् गया संसदीय क्षेत्रतः राष्ट्रीय जनतांत्रिक संयुतेः प्रत्याशिः हिन्दुस्तानी आवाम मोर्चा इत्येतत् दलीयः अध्यक्षः जीतन राम मांझी इत्येषः निर्वाचनं स्पर्धते। गयास्थले निर्वाचन प्रचारस्य अनन्तरं प्रधानमन्त्री पूर्णिया स्थलम् उपेत्य प्रचारं समाचरेत्। पूर्णिया संसदीय क्षेत्रतः पूर्वसांसदः पप्पू यादवः निर्दलीय प्रत्याशित्वेन स्वीयं नामाङ्कनं प्रस्तुतवान् अस्ति। तत्रैव आरजेडी इति दलपक्षतः बीमा भारती अथ राष्ट्रीय जनतांत्रिक संयुति पक्षतः जेडीयू इति दलस्य सांसदः सन्तोषः कुशवाहा इत्येषः प्रत्याशित्वेन स्पर्ध्यते। बिहार राज्ये प्रचारानन्तरं प्रधानमन्त्री नरेन्द्र मोदी पश्चिम बंगालं गच्छेत्। तत्र मध्याह्ने प्रायः 2:30 प्रधानमन्त्री प्रथमां जनसभां बालूरघाट इति स्थले सम्बोधयेत्। एतस्मिन् बालूरघाट इति स्थले पश्चिम बंगालस्य भाजपेति दलस्य प्रदेशाध्यक्षः सुकान्त मजूमदारः निर्वाचनरणे अस्ति। इतः अनन्तरं प्रधानमन्त्रिणः द्वितीया जनसभा तत्र पश्चिम बंगालस्य एव रायगंजस्थले आयोजिता स्यात्। प्रधानमन्त्री नरेन्द्र मोदी गतदिने केरल राज्यस्य त्रिशूरस्थले नैर्वाचनिकीं जनसभां सम्बोधितवान्। अत्रान्तरे सः तत्रत्यं LDF-UDF इति दलद्वयम् अपि आलक्ष्य वाक्प्रहारं कृतवान्। प्रधानमन्त्री उक्तवान् यत् दिल्लीप्रदेशे सम्मिल्य परिवारवादं समर्थयत्। उक्तं संगठनद्वयं केरलराज्ये परस्परं विरुध्य निर्वाचनरणे अस्ति। सममेव प्रधानमन्त्री भाजपेति दलेन प्रकाशितं संकल्पपत्रम् अवलम्ब्य कथितवान् यत् भारतीय जनता पार्टी इति दलेन कृताः समेऽपि संकल्पाः अवश्यं पूरयिष्यन्ते। तावत् राज्ये सहकारी बैंकेषु सञ्जातं भ्रष्टाचारमपि प्रधानमन्त्री उल्लिखितवान्। अथ जनान् समाश्वसितवान् यत् भवतां धनराशिः भवद्भ्यः अवश्यं प्रापयिष्यते। एतस्मिन् प्रकरणे प्रधानमन्त्री कांग्रेस दलस्य नेतारं राहुल गान्धिम् अपि समालोचितवान्। कांग्रेस के एक बड़े नेता जिनको यूपी में
अपनी खानदानी सीट पर इज्जत बचाना मुश्किल हो गया है और उन्होंने केरला में अपना नया ठिकाना बना लिया है। चुनाव जीतने के लिए यहां कांग्रेस ने उस संगठन के पॉलिटिकल विंग से बैकडोर समझौता किया है जिसको देश में देश विरोधी प्रवृत्ति के लिए बैन किया गया है। लेकिन क्या आपने कभी सुना है कांग्रेस के इन नेताओं के मुंह से कभी भी कोऑपरेटिव बैंक के स्कैम के लिए कैसे पैसे लूटे हैं एक शब्द बोलते हैं क्या? कांग्रेस के ये युवराज केरला के लोगों से वोट तो मांगेंगे लेकिन आपके हक में आपके मुद्दों पर एक शब्द भी नहीं बोलेंगे। प्रधानमंत्री नरेंद्र मोदी स्वीयां द्वितीयां जनसभां केरलराज्यस्यैव तिरुवनन्तपुरं स्थिते अट्टिङ्गलस्थले सम्बोधितवान्। अत्रान्तरे सः राज्ये व्याप्तं भ्रष्टाचारमालक्ष्य पुनः एकदा LDF-UDF इति दलद्वयं कट्वालोचितवान्। केरलराज्ये प्रचारानन्तरं प्रधानमन्त्री नरेंद्र मोदी गतसायं तमिलनाडुराज्यं प्राप्तवान्। तत्र तिरुनेल्वेलीति स्थले एकां जनसभां सः उद्बोधितवान्। अवधेयं यत् तमिलनाडुराज्यस्य सर्वेषु अपि 39 आसनेषु प्रथमचरणात्मकं मतदानम् एप्रिल मासस्य 19 दिनाङ्के अनुष्ठास्यते इति। तत्रैव लोकसभा निर्वाचनमुद्दिश्य गृहमन्त्री अथ भाजपेति दलस्य वरिष्ठः नेता अमितशाहः अद्य जम्मू उत्तराखण्ड मध्यप्रदेशेषु जनसभाः समाचरेत्। लोकसभा निर्वाचनमालक्ष्य प्रचारक्रमे केन्द्रीय गृहमन्त्री अथ भाजपेति दलस्य वरिष्ठः नेता अमितशाहः त्रिपुरा राज्यस्य अगरतलास्थले नैर्वाचनिकजनसभायां सम्मिलितः अभवत्। अत्रान्तरे अमितशाहः उक्तवान् यत् नरेन्द्र मोदी प्रशासनेन आदिवासिनां सम्मानार्थं तेषां सुरक्षायै अथ समावेशि विकासमुद्दिश्य सकलेऽपि देशे न केवलं विकासकार्याणि सञ्चालितानि प्रत्युत तैः सहैव सम आनेतुं कार्यमपि कृतवान् अस्ति। लोकसभा निर्वाचनमालक्ष्य भारतीय जनता पार्टी दलेन जवीयगत्या प्रचारः विधीयमानः अस्ति। अत्र क्रमे भारतीय जनता पार्टी दलस्य अध्यक्षः JP नड्डा तमिलनाडुराज्ये 3 स्थलेषु मार्गप्रचारं कुर्यात्। उत्तराखण्ड राज्यस्य मसूरी इत्यत्र भाजपादलस्य राष्ट्रीय अध्यक्षः JP नड्डा राज्यस्य मुख्यमन्त्रिणा पुष्कर सिंह धामी इत्यनेन सह एकस्यां नैर्वाचनिकजनसभायां सहभागं कृतवान्। एतस्मिन् अवसरे जनसभां सम्बोधयन् भाजपादलाध्यक्षः विगत 10 वर्षेषु मोदीप्रशासने राजनीतेः परिभाषा परिवर्तनसम्बन्धिनं विषयं प्रतिपादितवान्। कांग्रेस महासचिवा प्रियंका गांधी अलवर लोकसभासनतः कांग्रेस प्रत्याशिनः समर्थने तत्र अलवर नगरे प्रचारयात्राम् अकरोत्। तया सह राजस्थान राज्यस्य पूर्व मुख्यमंत्री अशोक गहलोतः कांग्रेस प्रत्याशिनौ ललित यादवः भंवर जितेन्द्र सिंहः च उपस्थितौ आस्ताम्। मार्गं परितः स्थिताः लोकाः कांग्रेस नेतॄणाम् अभिवादनं तत्र कृतवन्तः। अवधातव्यं यत् कांग्रेस दलेन एतस्मात् आसनात् ललित यादवः प्रत्याशी उद्घोषितः अस्ति। यः च विधायकः अपि अस्ति। तत्रैव भारतीय जनता पार्टी दलस्य नेता अथ केन्द्रीय मन्त्री भूपेन्द्र यादवः अपि एतस्मात् एव आसनात् निर्वाचनसङ्गरे अस्ति। कांग्रेस नेता राहुल गान्धी सप्ताहावधिकप्रवासार्थं केरल राज्यं प्राप्तवान्। सः स्वीये लोकसभा क्षेत्रे वायनाड इत्यत्र अस्ति। राहुल गान्धी पुनरेकवारम् एतस्मात् एव लोकसभासनात् प्रत्याशी अस्ति। गतदिने असौ तत्र नैर्वाचनिक प्रचारयात्रां कृतवान्। एतस्मात् आसनात् विजयावाप्तये राहुल गान्धी कठोर संघर्षं समक्षं कुर्यात् इति आशासे। इंडी संयुतेः प्रमुखदलेषु अन्यतमेन CPI इति दलेन एतस्मात् आसनात् एनी राजा इत्येषा प्रत्याशिनी घोषिता आसीत्।
तत्रैव भाजपादलपक्षतया के सुरेन्द्रन् इत्यसौ निर्वाचनसङ्गरे योद्धा अस्ति। प्रचारयात्रायाः अवसरे राहुल गान्धिः भाजपादलम् आलोचयन् उक्तवान् यत् एषः मुख्यद्वन्द्वः कांग्रेस राष्ट्रीय स्वयंसेवक संघयोः विचारधारायाः अस्ति। उत्तराखंड राज्यस्थितानां बदरीनाथ केदारनाथ गंगोत्री यमुनोत्री इति चतुर्धाम्नां यात्रायै ऑनलाइन पंजीकरण प्रक्रिया समारब्धा जाता। उत्तराखंड पर्यटन विकास परिषदा ऐषमः अपि यात्रिणां संख्यां सीमितां कर्तुम् एतावता कापि व्यवस्था न कृता अस्ति। ध्येयं यत् केदारनाथ यमुनोत्री गंगोत्री धाम्नां कपाटाः मे मासस्य 10 दिनाङ्के उद्घाटयिष्यन्ते, अथ बदरीनाथ धाम्नः द्वारं मे मासस्य 12 दिनाङ्कात् दर्शनार्थम् उद्घाटितं स्यात्। पवित्रायै श्री अमरनाथ यात्रायै गमनेच्छुकेभ्यः श्रद्धालुभ्यः पंजीकरण प्रक्रिया समारब्धा अस्ति। यात्रायाः पंजीकरणाय स्वास्थ्य प्रमाणपत्रम् अनिवार्यमस्ति। देशे विद्यमानेषु 4 बैंकेषु जम्मू कश्मीर बैंक, पंजाब नेशनल बैंक, भारतीय स्टेट बैंक अथ येस बैंक इत्येतेषु पंजीयन सुविधा अस्ति। चैत्रमासस्य शुक्लपक्षस्य अद्य अष्टमी तिथिः अस्ति। नवरात्रपर्वणः च अष्टमं दिनम्। अद्य श्रीदुर्गायाः महागौरी स्वरूपस्य अर्चनं भवति। एतस्मिन् अवसरे मन्दिरेषु श्रद्धालूनाम् अतिसम्मर्दः अस्ति। अद्य एव कन्यापूजनपुरस्सरं श्रद्धालवः महागौर्याः समर्चनं कुर्वन्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।